राजप्राप्ति अर्थम अप्राप्तो लक्ष्मी प्राप्ति अर्थम प्राप्य लक्ष्म्याः चिरकाल संरक्षणार्थम गृहे सभायां राजद्वारे सर्वत्र यश विजय लाभादि प्राप्त्यर्थम सकल मनकामना संसिद्धि अर्थम मम जन्मकुंडल्यां वर्षकुंडल्यां गृहे गोचरे दशायां अंतर्दशायां शुभफल प्राप्त्यर्थम अद्य श्री गणेश इत्यादि सर्व पाषाण मूर्तौ प्राण प्रतिष्ठा अंगभूतं श्री गणेश यागाख कर्मणि समये श्री गणेश।